अथ तृतीयः सर्गः। सुग्रीवस्य वचः श्रुत्वा हेतुमत्परमार्थवत् प्रतिजग्राह काकुत्स्थो हनूमन्तमथाब्रवीत्। तपसा सेतुबन्धेन सागरोच्छोषणेन च सर्वथापि समर्थोऽस्मि सागरस्यास्य लङ्घने। कति दुर्गाणि दुर्गाया लङ्कायास्तद्ब्रवीष्व मे। ज्ञातुमिच्छामि तत्सर्वम् दर्शनादिववानर। बलस्य परिमाणम् च द्वारदुर्गक्रियामपि गुप्तिकर्म च लङ्काया रक्षसाम् सदनानि च। यथा सुखम् यथावच्च लङ्कायामसि दृष्टवान् सर्वमाचक्ष्व तत्त्वेन सर्वथा कुशलो ह्यसि। श्रुत्वा रामस्य वचनम् हनूमान् मारुतात्मजः वाक्यम् वाक्यविदाम् श्रेष्ठो रामम् पुनरथाब्रवीत्। श्रूयताम् सर्वमाख्यास्ये दुर्गकर्मविधानतः। गुप्ता पुरी यथा लङ्का रक्षिता च यथा बलैः राक्षसाश्च यथा स्निग्धा रावणस्य च तेजसा। पराम् समृद्धिम् लङ्कायाः सागरस्य च भीमताम् विभागम् च बलौघस्य निर्देशम् वाहनस्य च। एवमुक्त्वा कपिः श्रेष्ठः कथयामास तत्त्वतः। हृष्टप्रमुदिता लङ्का मत्तद्विपसमाकुला महती रथसम्पूर्णा रक्षो गणनिषेविता। दृढबद्धकपाटानि महापरिघवन्ति च चत्वारि विपुलान्यस्या द्वाराणि सुमहान्ति च। तत्रेषूपलयन्त्राणि बलवन्ति महान्ति च। आगतम् प्रति सैन्यम् तैस्तत्र प्रतिनिवार्यते। द्वारेषु संस्कृता भीमाः कालाय समयाश्रिताः शतशो रचिता वीरैः शतघ्न्यो रक्षसाम् गणैः। सौवर्णस्तु महांस्तस्याः प्राकारो दुष्प्रदर्शनः मणिविद्रुमवैदूर्यमुक्ता विरचितान्तरः। सर्वतश्च महाभीमाः शीततोया महाशुभाः अगाधाग्राहवत्यश्च परिखामीनसेविताः। द्वारेषु तासाम् चत्वारः सङ्क्रमाः परमायताः यन्त्रैरुपेता बहुभिर्महद्भिर्गृहपङ्क्तिभिः। त्रायन्ते सङ्क्रमास्तत्र परसैन्यागते सति यन्त्रैस्तैरवकीर्यन्ते परिखासु समन्ततः। एकस्त्वकम्प्यो बलवान् सङ्क्रमस्सु महादृढः काञ्चनैर्बहुभिस्तम्भैर्वेदिकाभिश्च शोभितः। स्वयम् प्रकृतिमापन्नो युयुत्सु राम रावणः उत्थितश्चाप्रमत्तश्च बलानामनुदर्शने। लङ्का पुनर्निरालम्बा देवदुर्गा भयावहा नादेयम् पार्वतम् वान्यम् कृत्रिमम् च चतुर्विधम्। स्थिता पारे समुद्रस्य दूरपारस्य राघव नौपथश्चापि नास्त्यत्र निरुद्देशश्च सर्वतः। शैलाग्रे रचिता दुर्गा सा पूर्देवपुरोपमा वाजिवारणसम्पूर्णा लङ्का परमदुर्जया। परिखाश्च शतघ्न्यश्च यन्त्राणि विविधानि च शोभयन्ति पुरीम् लङ्काम् रावणस्य दुरात्मनः। अयुतम् रक्षसामत्र पूर्वद्वारम् समाश्रितम् शूलहस्ता दुराधर्षाः सर्वे खड्गाग्रयोधिनः। नियुतम् रक्षसामत्र दक्षिणद्वारमाश्रितम् चतुरङ्गेण सैन्येन योधास्तत्राप्यनुत्तमाः। प्रयुतम् रक्षसामत्र पश्चिमद्वारमाश्रितम् चर्मखड्गधराः सर्वे तथा सर्वास्त्रकोविदाः। न्यर्बुदम् रक्षसामत्र उत्तरद्वारमाश्रितम् रथिनश्चाश्ववाहाश्च कुलपुत्राः सुपूजिताः। शतशोथसहस्राणि मध्यमम् स्कन्धमाश्रिताः। यातु दानादुराधर्षाः साग्रकोटिश्च रक्षसाम् ते मया सङ्क्रमा भग्नाः परिखाश्चावपूरिताः। दग्धा च नगरी लङ्का प्राकाराश्चावसादिताः। बलैकदेशः क्षपितो राक्षसानाम् महात्मनाम् येन केन तु मार्गेण तरामवरुणालयम्। हतेति नगरी लङ्का वानरैरुपधार्यताम्
अङ्गदो द्विविदो मैन्दो जाम्बवान् पनसो नलः नीलः सेनापतिश्चैव बलशेषेण किन्तवा प्लवमाना हि गत्वा ताम् रावणस्य महापुरीम् सपर्वतवनाम् भित्त्वा सखाताम् च सतोरणाम् सप्राकाराम् सभवनामानयिष्यन्ति राघव एवमाज्ञापय क्षिप्रम् बलानाम् सर्वसङ्ग्रहम् मुहूर्तेन तु युक्तेन प्रस्थानमभिरोचय इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 3. सर्गः।